Hi all, welcome to Amma videos. Kushbu Kumar EJ at Kusma 997. Sivananda లహరిలోని శ్లోకాలు చదువుకుంటున్నాం కదండి. ఇంతవరకు మనం 30 శ్లోకాలను చదవటం జరిగింది. సోదరి కళ్యాణి పఠనం. మరి ఈరోజు మనం 31 నుండి 40 శ్లోకాలు కళ్యాణి పఠించిందండి. మరి వాటిని వినేద్దామా? మరి వీడియో చివరిదాకా చూడండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ పెట్టండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. వినేద్దానండి. శ్లోకాలను క్రమబద్ధంలో చక్కగా విశదీకరించి పఠిస్తోందండి. అర్థవంతంగా ఉంటుంది కదా. ఈరోజు 31వ శ్లోకం ముందుగా. నాలంబా పరమోపకారకమిదం త్వేకం పశూనాం పతే పశ్యన్ కుక్షిగతాన్ చరాచరగణాన్ బాహ్యస్థితాన్ రక్షితుం సర్వామర్త్యపలాయనౌషధం అతిజ్వాలాకరం భీకరం నిక్షిప్తం గరళం గళేన గిళితం నోద్గీర్ణమేవ త్వయా. ज्वालोग्रः सकलामरातिभयदः क्ष्वेलः कथं वा त्वया दृष्टः किञ्च करे धृतः करतले किं पक्वजम्बूफलं जिह्वायां निहितश्च सित्तखुटिका वा कण्ठदेशे भृतः किं ते नीलमणिर्विभूषणमयं शम्भो महात्मन् वद. नालं वा सकृदेव देव भवतः सेवानतिर्वानुतिः पूजा वा स्मरणं कथाश्रवणमप्यालोकनं मादृशां स्वामिन् अस्थिरदेवतानुसरणायासेन किं लभ्यते का वा मुक्तिरितः कुतो भवति चेत् किं प्रार्थनीयं तदा. किं ब्रूमस्तव साहसं पशुपते कस्यास्ति शम्भो भवद्धैर्यं चेदृशमात्मनस्थितिरियं चान्यैः कथं लभ्यते भ्रश्यद्देवगणं त्रसन्मुनिगणं नश्यत्प्रपञ्चं लयं पश्यन्निर्भय एक एव विहारत्यानन्दसान्द्रो भवान्. योगक्षेमधुरन्धरस्य सकलश्रेयः प्रदोद्योगिनो दृष्टादृष्टमतोपदेशकृतिनो बाह्यान्तरव्यापिनः सर्वज्ञस्य दयाकरस्य भवतः किं वेदितव्यं मया शम्भो त्वं परमान्तरङ्ग इति मे चित्ते स्मराम्यन्वहम्. भक्तो भक्तिगुणावृते मुदमृतापूर्णे प्रसन्ने मनः कुम्भे साम्ब तवाङ्घ्रिपल्लवयुगं संस्थाप्य संवित्फलं सत्वं मन्त्रमुदीरयन्निजशरीरागारशुद्धिं वहन् पुण्याहं प्रकटीकरोमि रुचिरं कल्याणमापादयन्. आम्नायां बुद्धिमादरेण सुमनःसङ्खा समुद्यन्मनो मन्थानं दृढभक्तिरज्जुसहितं कृत्वा मथित्वा ततः सोमं कल्पतरुं सुपर्वसुरभिं चिन्तामणिं धीमतां नित्यानन्दसुधां निरन्तररमा सौभाग्यमातन्वते. प्राक्पुण्याचलमार्गदर्शितसुधामूर्तिः प्रसन्नः शिवः सोमसद्गुणसेवितो मृगधरः पूर्णस्तमो मोचकः चेतः पुष्करलक्षितो भवति चेदानन्दपाथोनिधिः प्रागल्भ्येन विजृम्भते सुमनसां वृत्तिस्तदा जायते. धर्मो मे चतुरङ्घ्रिकः सुचरितः पापं विनाशं गतः कामक्रोधमदादयो विगलिताः कालासुखाविष्कृताः ज्ञानानन्त्यमहौषधिः सुफलिता कैवल्यनाथे सदा मान्ये मानसपुण्डरीकनगरे राजावतंसे स्थिते. धीयन्त्रेण वचोघटेन कविताकुल्योपकुल्याक्रमैः अनीतैश्च सदाशिवस्य चरिताम्भोराशिदिव्यामृतैः हृत्केदारयुताश्च भक्तिकलमा साफल्यमातन्वते दुर्भिक्षान्मम सेवकस्य भगवन् विश्वेश भीतिः कुतः. ఈ రోజుకి ఇంతటితో చాలిద్దాం. మిగిలిన శ్లోకాలు మరో వీడియోలో విందామా? All in one channel for all types of videos, spiritual, educational, cultural, etcetera. మరి తప్పక చూస్తారు కదా, చూస్తూనే ఉండండి. మిగిలిన అంశాలను మరో వీడియోలో. అమ్మా videos, Kusuma Kumari J at Kusma 997. Keep watching.